अष्टमस्तबकः चरित्रत्रयम् अनुष्टुप्वृत्तं महिषासुरमर्दिनी स्तोत्रम्। तमसामभितो हन्ता चण्डिकाः सवासरः सतां हृदयराजीव विकासाय प्रकल्पतां या निद्रा सर्वभूतानां योगनिद्रा रमापते ईड्यतां सा महाकाली महाकालसखी सखे विरिञ्चिनास्तु ते मातः कालित्वं चेन्न मुञ्चसि मधुकैटभसंहारं करोतु प्रथमच्युतः वासः काशीनिकाशा यशोऽलङ्कृतदिक्मुखः महोग्रविक्रमाद्यस्मा दासीदाजौ पराङ्मुखः यत्प्रतापेन सन्तप्तो मन्ये बाणवरूपभृत् भगवाननलोद्यापि सिन्धुवासं न मुञ्चते कूर्वाणे भूतगदनं यस्मिन् विस्मितचेतसः एष एवान्तकूर्णाः मिथ्यासीदन्तकस्य धीः रणे येनातिरस्कृत्य त्यक्तो राक्षसैत्यतः चिराय हरिदेशेषु कोणेशः प्राप्तवान् यशः यं नियन्तुमशक्तस्य कुर्वाणमसति क्रियाः नियन्तु रसतामासि वाशिनो मलिनं यशः बाहुलीयः पराभूतो यस्य प्रायेण मारुतः बभूव क्षणदान्तेषु कृतान्तपरिचारकः निधिन्येन जितो हित्वा राजराजः पलायितः स्पष्टं बभानमाधुर्यं प्राणानामखिलादपि यस्मिन्नुत्तरपूर्वस्य दिश एकादशाधिपाः कुण्ठा बभूवुरात्मीय कण्ठोपमितकीर्तयः निजशुद्धान्तकान्तानां माननैरेव निश्चितं ललज्जयेह पुनर्जित्वा शूरमाणी सुधाकरम् बालस्यैव क्रीडनकैः प्रवीर्यस्य खेलतः लीलाकन्दुकधीरासि देवे दीधितिमालिनी क्रियामाचर शुद्धान्त भूविलासनिवारणं विष्टो सुदर्शनं चक्रं यस्य नापश्यदन्तरं महिषं तं महावीर्यं या सर्वसुरदेहजा अवधीद्दानवं तस्यै चण्डिकायै नमो नमः मुखं तवासेचनकं ध्यायं निरन्तरं मृगेन्द्रवाहे कालेन मृडस्त्वन्मुखतां गतः कार्तिकी चन्द्रवदना कालिन्दी वीचिदोर्लता अरुणाम्भोजचरणा जयति त्रिरुचिः शिवा यत्ते कचभरः कालो यद्बाहुर्लोकरक्षकः युक्तं द्वयं शिवे मध्य स्वरन्नाकोननाकरात् स्वदेहादेवया देवी प्रदीपादिव दीपिका आविर्बभूव देवानां स्तुवतां हर्तुमापदः धैर्यचातुर्यगाम्भीर्य वीर्यसौन्दर्यशालिनी रत्नं नितम्बिनी जातौ मेरिरेयां सुरासुराः यदीयहुं कृतज्ञले धूम्राक्षो भवदाहुतिः समाप्तिं भीषणं याव नैवावापविकथनं चामुण्डा शिवदूत्यो तले दारुणविक्रमे भक्षयामासु दुर्मूर्तिः कीर्तिभिः सह रक्षसा यस्या शूले जगामास्तं यशशुम्भनिशुम्भयोः नमामि विमलश्लोकां कौशिकीं नाम तामुमां यशोदा गर्भजनना यशोदां गोकुलस्य तां वन्दे भगवतीं नन्दां विन्ध्याचलनिवासिनी अम्बिकामुपतिष्ठन्ता मेताश्चण्डीम् अनुष्टुभः
प्रसन्ना साध्वलङ्कारा सिद्धपद्मेक्षणा इव इति श्रीमहर्षिरमणभगवत्पादान्तिने वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतिमुनेः ऋतौ मासहस्रे अष्टमस्तबकः समाप्तः इति द्वितीयं शतकम्।